शयनम् पद्मनाभम् सुरेशम् विश्वाधारम् गगनसदृशम् मेघवर्णम् शुभांगम् लक्ष्मीकांतम् कमलनयनम् योगिभिर्ध्यानगम्यम् वंदे विष्णु भवभयहरं सर्वलोकैकनाथम्। विष्णोर्नुकं वीर्याणि प्रवोचं यः पार्थिवानि विममे रजागुंसि यो अस्कभायदुत्तरगुं सदस्तं विचक्रमाणस्त्रेधोरुघायः तदस्य प्रियमभिपातो अस्याम् नरो यत्र देवय भो मदन्ते गुरुक्रमस्य स हि बन्धुरित्ता विष्णो पदे परमे मध्वमुत्सः प्रतद्विष्णुस्तपते वीर्याय मृगो न भीमः कुचरो गिरिष्टाः यस्योरिषु त्रिषु विक्रमणेषु अधिक्षियन्ति भुवनानि विश्वा परो मात्रया तनुवावृधान न ते महि त्वमन्वश्नुवन्ति उभे ते विद्मरजसे पृथिव्या विष्णो देवत्वम् परमस्य वित्से विचक्रमे पृथिवीमेष येता क्षेत्राय विष्णुर्मनुषे दशस्यन् ध्रुवासो अस्य वीरयोजना सह गुरुक्षितिगुं सुजनिमाचकार त्रिड्देव पृथिवीमेष येता विचक्रमे शतच्च संमहित्वा प्रविष्णुरस्तु तव सस्तवीयान् वेषगृह्यस्य स्तवीरस्य नाम वासुदेवं हृषीकेशं वामनं जलशायिनं जनार्दनं हरिं कृष्णं श्रीवक्षं गरुडध्वजं वाराहं पुंडरीकाक्षं नृसिंहं नरकांतकं अव्यक्तं शाश्वतं विष्णुं अनंतमजमव्ययम् नारायणं गदाध्यक्षं गोविंदं कीर्तिभाजनम्। ॐ नमो श्री वेंकटेशाय नमः। भवत्प्रभुः भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविधं नेत प्रधानपुरुषेश्वरः नारसिंहवपु श्रीमान् केशवः पुरुषोत्तमः सर्वशर्वशिवस्थाणुर्भूतादिर्निधिरम्ययः संभवो भावनो भक्त प्रभव प्रभुरीश्वरः स्वयंभू शंभुरादित्यः पुष्करक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो हृषीकेशः पद्मनाभो अमर औषधे चिन्तये द्विष्णुम् भोजने च जनार्दनम् शयने पद्मनाभम् च विवाहे च प्रजापतिम्। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृतैः स्वभावा करोमि यत् यत्
सकलं परस्मै।